श्रीमद्भागवत महापुराणं सप्तमस्कन्धः अथ नवमोऽध्यायः। ஏழாவது ஸ்கந்தம் ஒன்பதாவது அத்தியாயம். பிரகலாதன் ஸ்ரீ நரசிம்மரை துதித்தல். பிரகலாதஸ்துதிஹி. நாரத உவாச்ச ஏவம் சுராதயः सर्वे ब्रह्मरुद्रपुरःसराः नोपैतुमशकन्मन्यु संरम्भं सुधुरासदं साक्षात् श्रीप्रेक्षिता देवैर्दृष्ट्वा तन्महदद्भुतम् अदृष्टा अश्रुतपूर्वत्वात् सा नोपेयाय शङ्किता प्रह्लादं प्रेषयामास ब्रह्मावस्थितमन्तिके तातः प्रशमयोपेहि स्वपित्रे कुपितं प्रभुं तथेति शनकैराजन्महाभागवतोऽर्भकः उपेत्य भुवि कायेन ननाम विधृताञ्जलिः स्वपादमूले पतितं तमर्भकं विलोक्य देवः कृपया परिप्लुतः उत्थाप्य तच्छीष्णि अदधात्कराम्बुजं कालाहि वित्रस्तदीयां कृताभयम् स तत्करस्पर्शदुताखिलाशुभः सपद्यभिव्यक्तपरात्मदर्शनः तत्पादपद्मं हृदि निर्वृतो दधौ हृष्यत्तनुः क्लिन्न हृतश्रुलोचनः अस्तौक्षीधरिमेगाक्रं मनसा सुसमाहितः प्रेमगद्गतया वाचा तन्यस्तहृदये क्षणः। प्रह्लाद उवाच ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति समे हरिरुग्रजातेः मन्ये धनाभिजनरूपतपश्रुतौजस् तेजप्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् गजयूथपाय विप्राद्विषड्गुणयुधात् अरविन्दनाभ पादारविन्दविमुखाच्वपचं वरिष्ठं मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनानि सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यतामुखश्रीः तस्मादहं विगतविक्लवैश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषं नीचो जया गुणविसर्गमनुप्रविष्टः ऊयेत येन हि पुमाननुवर्णितेन सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यश्च मन्युमशुरश्च हतस्त्वयाद्य मोदेत साधुरभिवृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे रूपं नृसिंहविभयाय जना स्मरन्ति नाहं बिभेमि अजितते अधिभयानकास्य जिह्वार्कनेत्रभृगुडीरभसोग्रतंष्ट्रात् आन्ध्रस्रजक्षतजकेसरशङ्कुकर्णान्
निर्ह्रादभीतदिहिभादरिभिन्नकाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सलदुस्सहोग्र संसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलं प्रीतोपवर्गशरणं ह्यवसे कदा नु यस्मात् प्रिया प्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमदधियाहं भूमन् भ्रमामि वद मे तव दास्ययोगं सोऽहं प्रियस्य सुहृदः परदेवतायाः लीलाकथास्तव नृसिंहविरिञ्चगीताः अञ्जस्तिधर्मि अनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालयहंससङ्गः बालस्य नेहशरणं पितरौ नृसिंह नाथस्य चागतमुदन्वति मज्जतो नौ तप्तस्य तत्प्रतिविदीर्य इहाञ्जसेष्टस्तावद्विभो तनुभृतां त्वदुपेक्षितानां यस्मिन् यतो यर्हि येन च यस्य यस्मात् यस्मै यथा यदुतयस्त्वपरः परो वा भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपं मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यदजयार्पितषोडशारं संसारचक्रमजकोऽतितरे त्वदन्यः सत्वं हि नित्यविजितात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशार्रे निष्पीड्यमानमुपकर्ष विभो प्रपन्नं दृष्टा मया दिवि विभो किल धिष्ण्यपानाम् आयुश्रियो विभव इच्छति याज्ञनोऽयं येऽस्मत्पितुः कुपितहास विजृम्भितभ्रू विस्फूर्जितेन लुलिता स तु ते निरस्तः तस्मादमुस्तनुभृतामहमाशिषोऽज्ञ आयुश्रियं विभवमैन्द्रियमाविरिञ्चात् नेचामि ते विलुलितानुर्विक्रमेण कालात्मनोपनय मां नुजभृत्य पार्श्वम् कुत्राशिषश्रुतिसुखा मृगतृष्णिरूपाः क्वेदं कलेवरमशेषरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवै शमयन् दुरापैः क्वाहं रजप्रभवैशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेऽर्पितः शिरसि पद्मकरप्रसादः नैषा परावरमतिर्भवतो ननु स्यात् जन्तोर्यतात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात्सुरर्षिणा भगवन् गृहीतः सोऽहं कथं नु विसृजे तव भृत्यः सेवां मत्प्राणरक्षणमनन्तपितुर्वदश्च मन्ये स्वभृत्य ऋषिवाक्यमृतं वितातुं
खड्गं प्रगृह्य यदवोचत् असद्विदित्सुः त्वामीश्वरो मदपरो वतुकं हरामि एकस्त्वमेव जगदेतदमुष्य यत्त्वम् आद्यन्तयो पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रः तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मन आत्मगूढम् अंभसि आनन्दशयनात् विरमत्समाधेर्नाभेरभूत् स्वकणिकावटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानस्त्वां बीजमात्मनि ततं स्वबहिर्विचिन्त्य नाविन्ददप्तशतमप्सु निमज्जमानो जातेऽङ्गुरे कतमुहोपलभेत बीजं सत्त्वात्मयोनिरतिविस्मित आस्थितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवातिसूक्ष्मं भूतेन्द्रियाशयमये विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरः करोरुनासास्य कर्णनयनाभरणायुताढ्यं मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेददृहावति बलौ मधुकैडभाख्यौ हत्वा नयच्छ्रुतिगणांस्तु रजस्तमश्च सत्वं तव प्रियतमां तनुमामनन्ति इत्थं मृतिर्यगृषिदेवजशावतारैर्लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तं चन्नः कलौ यदभवस्त्रियुगोतसत्त्वं नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधु तीव्रं कामातुरं हर्षशोकभयैषणार्थं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वैकतोच्युत विकर्षति मा वितृप्ता शिष्णोऽन्यतस्त्वकुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च फलदृक्वच कर्मशक्तिर्बह्व्यः सपत्न्यैव गेह पतिं लुनन्ति एवं स्वकर्मपतितं भव वैतरण्याम् अन्योन्यजन्ममरणाशनभीतं पश्यञ्जनं स्वपरविग्रहवैरमैत्रं हन्तेति पारचरपि ब्रूहि मूढमद्य कोऽन्वत्र ते किल गुरो भगवन् प्रयासः उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रह आर्तबन्धो किं तेन ते प्रियजनाननुसेवतां नः नैवोद्विजे परदुरत्यय वैतरण्यास्त्वद्वीर्यगायनमहामृतमग्नचित्तः
शोचे ततो विमुखचेतस इन्द्रियार्थं मायासुखाय बरमुद्वहतो विमूढान् प्रायेण देवमुनयस्व विमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यं त्वदस्य शरणं भ्रमतो नुपश्ये यन्मैथुनादिगृहमेधि सुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखदुःखं तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजं विषहेतधीरः मौनौ व्रतश्रुततपोद्ययनस्वधर्म व्याख्यारहो जपसमादय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युतनवात्र तु ताम्बिकानां रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ता समक्षमुभयत्र विचिन्वते त्वां योगेन वह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्निरिव निर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदस्त्यपि मनो वचसा निरुक्तं नैते गुणानगुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वाम् एवं विमृश्य सुधियो विरमन्ति शब्दात् तत्ते अर्हत्तमनमस्तुतिकर्म पूजाः कर्मस्मृतिश्चरणयो श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनः परमहंसगतौ लभेत नारद उवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यतमन्युरभाषत श्रीभगवानुवाच प्रह्लाद भद्रभद्रं ते प्रीतोऽहं ते असुरोत्तम वरं वृष्णीष्वाभिमतं कामपूरोऽस्म्यहं नृणां मामप्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं तप्तुमर्हति प्रीणन्ति ह्यतमां धीराः सर्वभावेन साधवः श्रेयस्कामा महाभागाः सर्वासाम् आशिषां पतिम् एवं प्रलोभ्यमानोऽपि वरैर्लोकप्रलोभनैः एकान्तित्वाद् भगवती नैचद्दानसुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।